श्रीगुरुभ्यो नमः। श्रीपरमात्मने नमः। श्रीपरमात्मने नमः। हरिः ओम्। हरिः ओम्। राजवेद्या राजगुह्य राजविद्या राजगुह्य योगो नाम नवमोऽध्यायः। श्रीभगवानुवाच श्रीभगवानुवाच इदं तु ते गुह्यतमम् इदं तु ते गुह्यतमम् प्रवक्ष्याम्यनसूयवे ज्ञानं विज्ञानसहितम् ये ज्ञात्वा मोक्षेषुवात् यज्ञात्वाक्षी निवासः शरणं सुहृत् प्रभवः प्रलयस्थानम् निधानं बीजमव्ययम् ॐ तत्सदिति श्रीमद्भगवद्गीता सुपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे राजविद्या राजगुह्ययोगो नाम नवमोऽध्यायः।